जय श्री कृष्ण दादा. जय श्री कृष्ण. घ्या. श्री हरी वसुदेव सुतं देवं कंस चाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं. श्री कृष्णौ वन्दे जगद्गुरुं. ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्. यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः. ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यन्तनविदुसुरासुरगणा देवाय तस्मै नमः. देवाय तस्मै नमः. ओम श्री गणेशाय नमः. ओम श्री परमात्मने नमः. अथ श्री विष्णु सहस्रनाम स्तोत्रम्. यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे. नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे. वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत. युधिष्ठिर उवाच किमेकं दैवतल्लोके किं वाप्येकं परायणं त्वन्तः कर्म चन्त प्राप्नुर्युर्मानवा शुभम्. को धर्मः भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात्. भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्वनाम सहस्रेण पुरुषः सततोऽथितः. तमेव चार्च्य नित्यं भक्त्या पुरुषमव्ययं ध्यायन्स्त्व नमश्चंश यजमानस्तमेव च. अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्. ब्रह्मण्यं सर्वधर्मज्ञं लोकाभिवर्धनं लोकनाथं अद्भुतं सर्वभूतभवोद्भवम्. एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चैर्नरः सदा. परमयो महत्तेज परमयो महत्तपः परमयो महद्ब्रह्म परमयः परायणम्. पवित्राणां पवित्रयो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानायो यः पिता. यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये. तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणु पापभयापहम्. यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये. ॐ विश्वं विष्णुरिष्कारो भूतभव्यभवत्प्रभुः भूतक्रूरभूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च. योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः. सर्वशर्वशस्तानुर्भूतादिव्ययः सम्भवो भावनो भर्ता प्रभुरीश्वरः. स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः. अप्रमेयो पद्मनाभो प्रभुः विश्वकर्मा मनुस्रष्टा स्थविष्ठस्थविरो ध्रुवः. अग्राह्य शाश्वत कृष्णो
लोहिताक्ष प्रतर्दनः प्रभूतस्तिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शक कृतज्ञ कृतिरात्मवान् सुरेशश्चरणं शर्म विश्वरेत्ता प्रजाभवः अहं संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुरसुम्ना सत्यः समात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुश्रा बभ्रुर्विश्वयो निश्चुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्विद्भानुर्विक्षस्वेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्युगश्चतुर्दंष्ट चतुर्भुजः भ्राज्ञिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयो निपुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्य वैद्य सदा योगी वीरः माधो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महादृक् महेश्वासो महीभर्ता श्रीनिवासस्तताङ्गतिः अनिरुद्धस्तुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्धर्मणो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपा पद्मनाभ प्रजापति मृत्यु सर्वसिंह संधाता संधिमातिरः अजो दुर्मल शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्त्रग्वि वाचस्पतिरुदारधीः अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्त संप्रमर्दनः अहस्तवर्तको वह्निर् अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट शिष्ट पृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च वियुक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप क्षिपिवष्टप्रकाशनः ओजस्तेजोदितिधर प्रकाशात्मा प्रतापनः स्पष्टारो मंत्र चंद्रांशुर्भास्करद्युतिः अमृतांशुद्भवो शशबिन्दुशेश्वरः औषधे भूतभव्य भवन्नाथ पवन पावनो नलः कामः कामकुप्तान्थः कामः कामप्रद प्रभुः युगादि कृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तयित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषोरशः क्रोधः क्रोधकुत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथित प्राण प्राणदो वासवानुजः अपानिधिर्दिष्टानम् अप्रमत्त प्रतिष्ठितः स्कंद स्कंदधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेव पुरन्दरः अशोकस्तारनस्तार शूरशौरिर्जनेश्वरः अनुकूलशतावर्त पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्दिर्दो रुद्धात्मा महाक्षो गरुडध्वजः अतुलश्चरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवान् मित्राशनः उद्भवक्षोभुणो देवः श्रीगर्भ परमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानो
संस्थान स्थानदो ध्रुवः परम स्पष्ट तुष्ट पुष्ट शुभे क्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठ पुरुष प्राण प्राण प्रणव पृथु हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार स्थावर स्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः सविष्टो भूर्धर्मयूपो महामुखः नक्षत्रनेमि नक्षत्री क्षमक्षामः समीहनः यज्ञयुजो महेशश्च लतुसतं सताङ्गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतस्सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सि रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अभिज्ञाता संसारविधाता कृतलक्षणः गभस्ति नेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गुप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमर्तपः सोम पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दातुतां पतिः जियो विनाक्षी मुकुन्दो मितविक्रमः अम्बो निधिर्नन्तात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नदः सत्यधर्मा त्रिविक्रमः महर्षि कृपलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तपत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमालिहलायुधः आदित्योऽतिरादित्यः सहिष्णुर्गतिसत्तमः सुधाखण्ड परशुर दारुणो द्रविणप्रदः दिवि स्पृक्सर्वव्यासो वाचस्पतिर्यो निजः त्रिसामा सामगस्साम निर्वाणं भेषजम्भिषक् सन्न्यासकुच्चमिशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशातिदसृष्टा कुमुदक कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवास श्रीपति श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा तत्कीर्ति छिन्न संशयः उदीर्णः सर्वतश्चक्षुर् अनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेव कामपालक कामी कान्तकृतागमः अनिर्षवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर् महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्र स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः
सर्वासु निलयो नलः दर्पः दर्पतो दुप्तो दोधरोऽथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकसवक्कि यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरः विषमशून्यो घृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामीतलोकदृक् सुमेधा मेधयो धन्यस्तत्तमेधाधराधरः तेजो वृषोदुतिधरः सर्वशत्रुभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगस्तु तन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभस्तुलोचनः अर्को वाजसंसङ्गी जयन्तः सर्वविजयी सुवर्णबिन्द्रक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशोमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदसिद्धश्चतुर्जिच्छत्रुतापनः न्यग्रोधो धूम्रोऽश्वस्तश्चाणूरान्ध्रनिषूदनः सहस्राचित् सप्तजिह्वः सप्तयदा सप्तवाहनः अमूर्तिर्नभोचिन्तो भयकृद्भयनाशनः अनुद्भरत् कुशस्थूलो गुणभृन्निर्गुणो महान् अधुतस्वधुतस्वास्य प्राग्वंशो वंशवर्धनः भारभूत्कथितो योगी योगिशः सर्वकामदः आश्रमक्षमक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यस्तत्यधर्मपरायणः अभिप्राय प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिर् विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रयोचन सुसीतारयोचनः अनन्तो हुतबुद्बुतास्तो नैकजो गृजः अनिर्विण्णशीलोधिष्ठानमद्भुतः सनातनतमः पीडः कपिरपयः स्वस्ति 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 भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्रे विक्रम्योजितशासनः शब्दादिकशब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेशलो दक्षो दक्षिणक्षेम्णामुरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तना उत्तारणो दुश्रुतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणस्तन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रेष्ठितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगसत्पथाचार प्राणप्रणवपणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तार सविता पितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञकृज्यज्ञि यज्ञभोग यज्ञसाधनः यज्ञन्तकृज्ञगुह्यम अन्नमन्नाद एव च आत्मयोनि स्वयरातो वैखानः सामगायनः देवकी नन्दन सृष्टा क्षितीश पापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपालक्षोभ्य सर्वप्रहणायुधः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपालक्षोभ्य सर्वप्रहणायुधः प्रहणायुध ओम नम इति. जय श्री कृष्ण दादा. जय श्री कृष्ण ताई. मृणाल ताई देव कॅमेरा ऑन करा ताई. जय श्री कृष्ण दादा. जय श्री कृष्ण ताई. एक मिनिट ना. हो. घ्या ताई.
जय श्री कृष्ण दादा। जय श्री कृष्ण। ओम ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्रपुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदार्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणोद्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो महात्मनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्वस्था सविस्तरसविरो ध्रुवः अग्राह्य शाश्वतकृष्णो लोहिताक्षप्रदर्शनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशशरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरस्थितः तुषाकपिरमेयात्मा सर्वयोगविनिवृतः वसुर्वसुमना सत्यस्तमात्मा संवितस्तमः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिश्रुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्भुज अष्टचतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदातिजः अनघो विजयो चेता विश्वयो निपुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः शुचिरुचितः अतीन्द्रसङ्ग्रहः सर्गोत्तात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृतुः महेश्वासो महीकर्ता श्रीनिवासं सतां अनिरुद्धसुरानन्दो गोविन्दो गोपिदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तपः पद्मनाभः प्रजापतिः अमृत्युस्सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मरशरणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषत्रग्विवाचस्पतिरुदारधीः अग्रणीरग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृत्तात्मा संवृत्त संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहन्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धसङ्कल्पस्थितिदस्थितिसाधनः शाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षितिभीष्टप्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुः
भास्करच्युतिः अमृतांशुद्भवो भानुशशबिन्दुसुरेश्वरः औषधं जगतस्थेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेश शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणदो वासवानुजः अपाननिद्रदिस्थानम् अप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो तुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणसारशूरशौर्यजनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरकृत् महर्तिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदोद्भवः परर्धि परमस्पर्शः पृष्ठः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो व्यालः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुं प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रिक्षमक्षामत्समीहनः यज्ञ इज्जो महेश्चष्टः सत्तुं सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः मनोहरो क्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्तधर्मी सततक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृत्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको मृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधननितात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः
आदित्यो ज्योतिरादित्यस्तहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर्दारुणोद्रविणप्रदः दिवि स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः श्रीसामासामगस्तामस्निर्वाणं भेषजं विशप् संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्पृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमतां वरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतः चक्षुरनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरशौरिर्शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेव कामपालः कामीकान्तकृतागमः अनिर्देशवपुः विष्णुर्विरोनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः सव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिस्तत्कृतिस्तत्ता सद्भुतिस्तत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्गुप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः एको नैकः सवक्काख्यं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गहि वीरः विषमशून्यो वृकाशीरचलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रमृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिता शुभांगो लोकसारंग सुतंतु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्नाभत्सुलोचनः अर्को वाजशन शृंगी जयंत सर्वपिच्छै सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महारथो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुतापनः न्यग्रोधोदुम्बरो श्वस्तश्चाणुरान्द्रनिषूदनः सहस्राजित् सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणनिर्गुणो महान् अधृतस्वधृतस्वास्य प्राङ्वंशो वंशवर्धनः भारभृत्कथितो योगी योगिशः सर्वकामदः आश्रमश्रमणः श्यामः सुपर्णो वायुवाहनः
धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायाख्यार्हो सत्यकृत्स्थितिवर्धनः विहाय सगतिर्षोति सुरुचिरुत्सभुक्तिभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो रविलोचनः अनन्तो भोक्ता सुखदो नैकजो वृजः अनि अनन्तो भोक्ता सुखदो नैकजो व्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदत्स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रम्यूजितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दृशकृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणस्तन्तो जीवनः परतवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मजन्मादि जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञि यज्ञभृत् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकीनन्दनः सृष्टा पापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्गन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री शारङ्गन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम